ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य स्वर्गवक्राद्या वरदध्या वरत्सदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनब्धारं सौत्रे पौत्रमकल्मषं पराशरात्मजं वन्दे सुखदाधं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अभिकाराय शुद्धाय नित्याय परमात्मने सदेहरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय नमोवाच श्रद्धा धर्माणि शेषेण भावनानि सर्वतः युधिष्ठिरवत्सान्तनवं पुनरेवाप्यवाषतः युधिष्ठिरोवाच किमेघं दैवतं लोके किं वाभ्येघं परायणं सुबन्धकं कमर्चन्द प्रज्ञैर्माणवासवं को धर्मः सर्वधर्माणां भवतः परमोपदः किं जपं मुच्यते जन्मसंसारबन्धनात् श्रीविष्णुवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुवर्णामसकश्चेन पुरुषः सततोत्थितः तमेव साञ्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन्तु वन्दमस्यञ्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदिक्कादिको भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमोदः यद्भक्त्या पुण्डरीकाक्षं स्तवैरस्यन्नरस्तदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो यप्यथाः यतः सर्वाणि भूतानि भवद्ध्यातीकाकमे यस्मिन् च प्रलयं यामि पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मेष्ठो न पापभयावहं यानि नामानि गौणानि विज्ञातानि महात्मनः ऋषिभिः परिगीतानि तानि पश्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः सन्थोऽनुष्ठत्तदा देवो भगवान् देवकीसुतः सद्भवो वेदं शक्तिर्देवकीनन्दनः त्रिसामाकृतियं तस्य शान्त्यर्थे विनियुज्यते विष्णुं ज्येष्ठमहाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठत्यन्तः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां सद्भवो भानुर्बीजं देवकीनन्दनः सृष्टिः शक्तिः उद्भवक्षोभनो देवीति परमो मन्त्रः शङ्खबृह्णन्तकी चक्रीति कीलकं सार्ङ्गतन्वागदाधर इत्यस्तं रताङ्गवाणिरक्षोभ्यैति नेत्रं त्रिसामासामकत्सामीति कवचम् आनन्तं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिक्पन्तः श्रीविश्वरूपैति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामस्तोत्र ध्यानम् क्षीरोदन्वप्रदेशे सुतिमणिविलसत्सैकते मुक्तिकानां मालाक्लुप्तासनस्तस्फटिकमणिर्भैर्मुक्तिकैर्मण्डिताङ्कः शुभ्रैरभ्रैरदभ्रैरुपरि विरसते मुक्तपीयूषवर्जैः आनन्देन पुण्यादरिनलिनगदा सङ्कपाणिर्मुकुन्तः भोगौ माधुर्यस्य नाभिर्वियदसुरनिलश्चन्द्रसौख्यौ च नेत्रे कर्णावासा शिरोद्यौर्मुखमग्विदगणो यस्य वाप्तेयमप्तिः अन्धस्तं यस्य विश्वं सुरनरगो भोगि गन्धर्वदैत्यै चित्रं रं यदेतं त्रिभुवनभूषं विष्णुवेशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनतदुसं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिगर्ध्यानगम्यं वन्दे विष्णुं भवभयकरं सर्वलोकैकनाथं मेघश्यामं वीतकौसैयवासं श्रीवत्साङ्गं कौस्तुभोत्पासिताङ्गं पुण्यो वेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्त भूतानामादिभूताय भूप्रदे अनेकरूपरूपाय विष्णवे प्रभविष्णवे सजङ्गचक्रं स्करीडकुण्डलं कबीतवस्त्रं सरसीरुगेक्षणं सकारवक्षस्थलसो विकौस्तुभं नमामि विष्णुं सरसा चतुर्भुजं साह्यायां पारिजातस्य हेमसिंहासनोपरि आसीनं अम्बुदस्यामं यदाक्षमलं कृतं
చంద్రాననం చతుర్భాగం శ్రీవత్సాంగితవక్షసం రుక్మిణీ సత్యమాభాభ్యాం సఖితం కృష్ణమాశ్రయే. హరి ఓం. విశ్వం విష్ణుర్వశకారో భూతభవ్యభవత్ప్రభుః భూతకృద్భూతకృద్భావో భూతాత్మా భూతభావనః భూతాత్మా పరమాత్మా చ ముక్తానాం పరమాగతిః అవ్యయః పురుషः సాక్షి క్షేత్రజ్ఞోక్షర ఏవ చ యోగో యోగవిధాన్ నేతా ప్రధానపురుషేశ్వరः నారసింహవశ్చేమాన్ కేశవः పురుషోత్తమः సర్వः సర్వశివత్తానుర్భూతాదిర్నిధిరవ్యయः సంభవ భావనో భర్త ప్రభవ ప్రపురేశ్వరः స్వయంభుస్తంభురాదిత్య పుష్కరాక్షో మహస్వరः అనాధినిధనో దాదా విదాదాదాదురుత్తమః అభ్రమేయో ఋషికేశ పద్మనాభో వరప్రభుః విశ్వకర్మా మణుత్వష్టాస్తవిష్టత్తవిరోద్రువః అగ్రాఖ్యశాశ్వత కృష్ణో లోకితాక్షప్రదర్శనః ప్రబోధత్రికగుప్ధామ పవిత్రం మంగళంబరం. ఈశాన ప్రాణదో ప్రాణో జ్యేష్ఠ శ్రేష్ఠ ప్రజాపతి హిరణ్యగర్భో భూగర్భో మాతవో మతసూతనః ఈశ్వరో విక్రమే ధన్వీ మేధావీ విక్రమక్రమః అనుత్తమో దురాదర్శ కృతజ్ఞ కృతిరాత్మవాన్ సురేశర్ణం శర్మ విశ్వరేధా ప్రజాపవాన్ సరోవ్యాళ ప్రద్యయ సర్వదర్శన అజ సర్వేశ్వర సిద్ధ సిద్ధ సర్వాదిరచ్యుత వృషాఘవీరమేయాత్మా సర్వయోగ వినిశ్చుత వసుర్వసమనా సత్య సమాత్మా సంమితస్తమః అమోఘ పుండరీకాక్షో విషకర్మా విషాకృతి రుద్రో భగతిరాభ్రవిశ్వయోనీసు చిత్రవః అమృతశాశ్వతస్థాణుర్వరారోగ్యో మహాతపః సర్వవిద్వాణుర్విశ్వక్సేనో జనార్దనా వేదో వేద విధవ్యంకో వేదాంకో వేదవిద్గవిః లోకాధ్యక్షసురాధ్యక్షో ధర్మాధ్యక్ష కృతకృతః చతురాత్మా చతుర్యూగ చతుర్ధం చతుర్భుజః ప్రాజిష్ణోర్భోజనం భోక్తా దహిష్ణో జగదాదిజః అనగో విజయో చేతా విశ్వయోని పునర్వసుః ఉపేంద్రో వామన ప్రాంశో రమోగత్సుతిరోజ్జితః అతీంద్ర సంకరగత్సర్గో వృతాత్మా నియమో యమః వేద్యో వైద్యః సదా యోగి వీరఘా మాధవో మధుః అతీంద్రియో మహామాయో మహోత్సాహో మహాబలః మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిః అనిర్దేవ్య బభుశ్చీమానమేయాత్మా మహాదిగర్ మహేశ్వాసో మహీవర్ధా శ్రీనివాస సదాంగతిః అనిరుద్ధసురానందో గోవిందో గోవిదాంబతిః మరీచిద్దమనోఘం సత్సువర్ణోపజగోత్తమః హిరణ్యనాభత్సుదవా పద్మనాభ ప్రజాపతిః అమృత్యుత్సర్వగృత్సంగత్సంతాతా సంతి మంత్రః అజో దుర్మష్ణः శాస్తా విధుర్ధాత్మా సురారిగా గురుర్గురుదమోదామత్ సత్య సత్యపరాక్రమః నిమిషో నిమిషస్రగ్వీ వాచస్పతిర్దారదీః అగ్రణీర్గ్రామణే శ్రీమాన్యాయో నేతా సమీరణః సహస్రమూర్ధా విశ్వాత్మా సహస్రాక్ష సహస్రపాద్ నివృత్తాత్మా సంప్రద సంప్రమర్దనః అగస్సంవర్తకో వగ్నీధరణోధరణీదః సుప్రసాద ప్రసన్నాత్మా విశ్వగురు విశ్వగురు సత్కర్తా సత్కృతస్సాదో జగ్నోర్నారాయణో నరః అసంఖ్యేయో ప్రమేయాత్మా విశిష్ట శిష్టకృత్సతి సిద్ధార్థ సిద్ధ సంకల్ప సిద్ధి తత్సిద్ధి సాధనః వృషాఖీ వృషభో విష్ణుర్విషపర్వా విషోదరః వర్ధనో వర్ధమానస్య వివిధ్య శుచితాకరః సుభుజో దుర్ధరో వాగ్మీ మహేంద్రో వసదో వధుః నైగరోపో బృహద్రో వత్సవివిష్ట ప్రకాశనః ఓజస్తేజోద్యుదితర ప్రకాశాత్మా ప్రతాపనః రుద్రస్పష్టాక్షరో మంత్ర సంత్రాంశోద్భాస్కరద్యుతిః అమృతాం సుద్భవో భాను ససబిందు సురేశ్వరః ఔషధం జగదచ్చేదో సత్య ధర్మ పరాక్రమః భూతభవ్య పవన్నాద భవన భావనో నలః కామః కామహృత్కాంత కామ కామప్రద ప్రభుః యుగాదిగరుద్యుగావర్ధో నైకమాయో మహాసనః అదృశ్యో వ్యక్తరూపత్స సకర్షదిదనంతజేన్ ఇష్టో విశిష్ట చిష్టేష్ట శిఖండీన కుశో వృషః క్రోధః క్రోధకర్తా విశ్వవాహుర్మహీధరః అచ్యుత ప్రదిత ప్రాణ ప్రాణదో వాసవానుజః అపాణితిరధిష్టానమప్రమత్త ప్రతిష్ఠితః స్కంద స్కందధరో దుర్యో వరదో వాయువాగణః వాసుదేవో బృహద్భానురాదిదేవ వరంతరః అశోకస్తారణస్తారः సూరః అనుకూల సదా వర్ధే పద్మనిరీక్షణః పద్మనాభోర్వింతాక్ష పద్మగర్భశరీరవర మగర్ధిరుద్ధో వృత్తాత్మా మహాక్షో గరుడధ్వజః సమయజ్ఞో హవిర్హరి సర్వలక్షణ లక్ష్యం యో లక్ష్మీవాన్ సమితజ్ఞః విక్షరో రోగితో మార్గో గేతుర్ధామోదరస్థః మహీధరో మహాభాగో ఉద్భవ క్షోభణో దేవ శ్రీగర్భ పరమేశ్వరః కరణం కారణం కర్తా విహర్తా గగనో గుహ వ్యవసాయో వివస్తాన సంతానస్థానదో ధ్రువః
परर्तीवरपस्पष्टदुष्टपुष्टद्वेक्षणः रामो विरामो विरजो मार्गोणीयोनियोनियां वीरशक्तिमतां श्रेष्ठो धर्मो धर्मवदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षतः ऋतुसुदर्शनकाल परमेष्टिवरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणु प्रमाणं बीजमव्ययम् अर्धोनर्धो महाकोशो महाभोको महाधरः अनिर्विण्णस्तविष्टो धर्मयुक्तो महामहः नक्षत्रनेमि नक्षत्रक्षमक्षामस्तवीजनां यज्ञो महे यज्ञकृतः सदाङ्गदे सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृतः सूक्ष्मः सुगुक्षः सुगतः सुकृतिः मनोहरो जितक्रोध वीरबाहुर्वितारणः स्वावणस्ववसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्से यत्र गर्भोदरेश्वरः धर्मगुरुधर्मी सततक्षरमक्षरम् अविज्ञातासहस्रांशुर्विधादाकृतलक्षणः कपस्तिनेमि सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवगुरुद्गुरुः उत्तरो गोपदीर्घोक्ता ज्ञानगम्यपराधरः शरीरभूतगुरुद्भोक्ता गभीन्द्रो भूर्दक्षिणः सोमभोवृतमत्सोम पुरुषोत्तमः विनयो जयत्सत्यसन्तो दासार्गः शाश्वताम्पतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अंबो निरनन्तात्मा महोदधियोऽन्तः अजो महार्घ स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मादिविक्रमः महर्षिकपिलाचार्य कृतज्ञोमेदिनीपतिः तिरुपतस्त्रदात्यक्षो महाशङ्ककृतान्तकृत् महावरागो गोविन्द सुषेण गणकाङ्गदीः गुह्यो गविरोगगणो गुप्तचक्रगदाधरः वेदास्वाङ्कोजितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृषः पुष्कराक्षो महामनः भगवानन्ती वनमालीगलायुताम् आदित्यो ज्योतिरादित्यः सकृष्णोर्गतिसत्तमः सुधन्वागण्डबलधारणो द्रविणप्रदः दिवस्फुरुत्सर्वकृत्यासो वाचस्पतिरयोनिजः त्रिसामासामगत्साम निर्वाणं द्वेषसंविषगम् सन्यासगरः समस्तान्तो निष्ठा शान्तिपरायणम् शुभाङ्कशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहिधो गोपदीर्घोक्ता वृषभाक्षो वृषप्रियः अणिवर्धी निवृत्तात्मा संक्षेप्ता क्षेमकृत्सिवः श्रीवत्सभक्षा श्रीवासश्रीपतिश्रीवताम्बराः श्रीधश्रीधश्रीनिवासश्रीनिधिश्रीविभावनः श्रीधरश्रीकरश्रेयश्रीमान् लोकत्रियाश्रयः स्वक्षस्वङ्कसदानन्तो नन्तिर्ज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा संकीर्ते सिन्न संशयः उदीर्न सर्वदक्षुरणी सस्वस्वदस्तिरः भूषयो भूषणो भूतिर्विशो गच्छो गणासनः अच्युष्मानच्युतकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिहृत प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिकागरीः कामदेव कामबाल कामी कान्तकृतागमः अनिर्ध्येव्यवभूर्विष्णोर्वीरोऽनन्तोदनञ्चयः ब्रह्मण्यो ब्रह्मगरुद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महादेजो महोरगः महाक्रतुर्महायज्ञा महायज्ञो महाकवि स्तव्यस्तव प्रियस्तोत्रं सुदितोद्धारणप्रियः पूर्णपुरैदा पुण्यपुण्यगणितनामयः मनोजवत्तीर्थकरो वसुरेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहवीः सत्कते सत्कृते सत्ता सद्बोधे सत्परायणाः सूरसेनो यदुश्रेष्ठः सन्निवासस्य यामनाम् वासुदेवः सर्वासुनलियो नलः दर्भगा दर्भदो दृप्तो दुर्धरो धावराजिराम् विश्वमूर्तेर्महामूर्ते दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्तिः सदाननः एको नैकः समक्यं यक्तः पदमनुत्तमम् लोकवन्तोर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हेमाङ्को वरङ्कः सन्तनाङ्गदीः वीरगाविषमत्शून्यो कृतासीरसलस्सलः अमानीमानधो मान्यो लोकस्वामीतु लोककृते सुमेधामेतुधो धन्यः सत्यमेधाधराधरः तेजो वृषो युधिधरः सर्वसत्रप्रथाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकः शङ्को गदाग्रहः चतुर्मूर्त्य चतुर्भागः चतुर्योगः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्भेदविदेहभात् समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्कल्लोकसारङ्कः सुदन्तोद्धन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभः सुलोचनः
अर्गोवादसरस्रङ्के जयन्तः सर्वविद्यैः स्वर्णवेन्तुरक्षोभ्यः सर्ववाकीश्वरेश्वराः महाव्रतो महाकर्तो महाभूतो महानिधि कुमुदकुन्दरकुन्दपर्जन्यभावनो निलः अमृतासो अमृतबभुः सर्वज्ञः सर्वतोमुखः सुलभस्य वरदसिद्धः शत्रुधावनः यग्रोतो तुम्बरो अश्वत्थचाणुरान्त्रशूद्रः सहस्राक्षः शब्ददिग्वः शब्देदा शब्दवाहनः अमूर्तिरनगोचिन्त्य भयनाशनः अणुर्बृहत्कृतस्थूलो गुणभृर्निर्गुणो महान् अग्रदस्वाग्रदस्वास्य प्राग्वंसो वंशवर्धनः वारगतितो योगी योगी स सर्वकामतः आश्रमश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेतो दण्डो दमयिता दमः अपराजितः सर्वसखा नियन्तो नियमो निमः सत्त्वभां सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्भोग प्रियगरुप्रीतिवर्धनः विगाय सगतिर्ज्योतिर्स्फुरसिकृतभुक्विभोः रविर्विलोचनः सूर्यादविदार्विलोचनः अनन्तगतभुक्ता सुगतो नैगतोग्रहः अनिर्विण्णः सदामर्षी लोकाधिष्ठानवद्भुतः सनातनतमः कपिलः कविरव्ययः स्वस्ति स्वस्ति दक्षिणः अरौद्रकुण्डली चक्रे विक्रम योजितसाधनः सप्तसहस्रशिरः सर्वरीकरः अग्रोरभ्ये सलो दक्षो दक्षिणक्षमिराम्बरः विश्वक्तमो वेदभव्यः पुण्यस्वर्णकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुष्प्रणादनः वीरः रक्षणः सन्तो जीवनं पर्यवस्थितः अनन्तरूपो अनन्तश्चेजिदमन्योर्वयावः सदरस्रोगभीरात्मा विदितो व्याधितोदितः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदाः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारणलियो दादा पुष्पगासः प्रजागरः उद्भगत्पद्पदाचार प्राणदः प्रणवप्रणः प्रमाणं प्राणलिय प्राणगर्प्राणजीवनः तत्त्वं दत्त्वविदेकात्मा जन्मगुरुतिजरादिघः भूर्भुवस्वस्तरुत्तारः सविधा प्रविधामः यज्ञो यज्ञवतिर्यज्ञ यज्ञाङ्को यज्ञवाहनः यज्ञपुरुर्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं चातो वैकानः सामगायनः देवकीनन्दनः सृष्टा क्षिती सद्भावनासनः सङ्घवृन्नन्दकी चक्री सार्गधन्वागदाधरः रताङ्गवाणिरक्षोभ्यः सर्वप्रकरणायुताः श्रीसर्वप्रकरणायुत ॐ नमः इति वनमाली गती सार्गे संगी चक्री जनन्दगी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतो वनमाली गती सार्गे संगी चक्री जनन्दगी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतो श्रीवासुदेव विरक्षतो ॐ नमः इति भीष्मोवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनां नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् एतं शृणुयान् नित्यं यज्ञाभिपरिकीर्तयेत् नासुवं प्राप्नुयात् किञ्चित् सौमित्रे समानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाः भक्तिमान् यस्तदोत्ताया सुतिर्दक्कथमानः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यतः प्राप्नोति विपुलं ख्याति प्राधान्यमेव च असलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवद्यरोगो यतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् भक्ति मुच्येत बन्धनात् भयान् मुच्येत भीतत्तु मुच्येदापन्नावतः दुर्गानधिकरत्यासु पुरुषोत्तमं सुवर्णामसहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्यो वासुदेवपरायणः सर्वभावसुद्धात्मा यादि ब्रह्मसनातनं न वासुदेव भक्तानां मुच्यते कवचित् जन्मगुरुर्विजराव्याधि नैवोपजायते इमं स्तवमतीयानः श्रद्धा भक्तिसमन्वितः युज्येदात्मशान्ति श्रीकृति सम्प्रतिकीर्तिभिः न क्रोधो न समात्सर्यं न लोभो नासुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसतन्त्रार्कनक्षत्रागं दिशोर्भूर्महोदति वासुदेवस्य वीर्येण विकृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोराक्षसं जगत्पते वर्धते तं कृष्णस्य सदाधरम् इन्द्रियाणि मनोभुक्तिः सत्त्वं तेजोबलं त्रिदि वासुदेवात्मकान्यागो क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचारः प्रथमं परिकल्पते
आधारप्रभो धर्मो धर्मस्य प्रवरुच्युतः ऋषयः पितरो देवा महाभूतानि दातवः जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्मजः वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णोर्महद्भूतं पृथग्भूतान्यमेव जः त्रिलोकाव्याप्य भूतात्मा मुक्ते विश्वभुगोऽव्यया इमं स्तवं भगवतो विष्णोर्यासेन कीर्तितम् पठयत्येत् पुरुषस्य प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतप्रभुमव्ययम् वदन्ति ये पुष्कराक्षं न देहान्ति पराभवम् न देहान्ति पराभवं नमयति अर्जुन उवाच पद्मभद्रविशालाक्ष पद्मनाभसरोत्तमाम् भक्तानामनुरक्तानां त्राता भवजनार्दनां श्रीभगवानुवाच यो मान्नाम सहस्रेण स्तोतुमिच्छति पाण्डवः श्लोकमेकेन श्लोकेन स्तुत एव न संशयं नमयति व्यास उवाच वासुनात् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमस्तुते श्रीवासुदेव नमस्तुत ॐ नमयति पार्वत्युवाच केनो भाग्येन लघुना विष्णोर्नाम सहस्रकं पठ्यतेर्पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीरामनाम वरान्ननवं नमयति ब्रह्मोवाच नमस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिरोर्वाघवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणवं नमयति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः दत्तश्चैर्विजयो भूते द्रवानितिर्मतिर्मम श्रीभगवानुवाच अनन्याच्चिन्तयन्तो मां ये जना पर्यवासते देशानित्यावयुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्धाविषण्णास्तिदलात्सवेताः घोरेषु यादिषु वर्तमानः संकीर्त्य नारायण सप्तमात्रं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा कृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायिति समर्पयामि हरि ओम्।